नमस्सर्वेभ्यः। रघुवंशस्य द्वादशस्य सर्गस्य अद्य पञ्चदशः पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। रघुवंशस्य द्वादशे सर्गे एतावता अर्धशतं श्लोकाः अस्माभिः अधीताः। अद्य अग्रे सरामः। 10 श्लोकान् आदौ पठित्वा तदनन्तरम् अध्ययनं प्रारभामहे। राघवास्त्रविदीर्णानां रावणं प्रतिरक्षसां तेषां शूर्पणखैवेका दुष्प्रवृत्तिहराभवत्। निग्रहात् स्वसुराप्तानां वधाच्च धनदानुजः रामेण निहितममेने पदं दशसु मूर्धसु। रक्षसां मृगरूपेण वञ्चयित्वा स राघवौ जहार सीतां पक्षीन्द्र प्रयास क्षणविघ्नितः। तौ सीतान्वेषिणौ गृध्रं लूनपक्षमपश्यताम् प्राणैर्दशरथप्रीतेरनृणं कण्ठवर्तिभिः। स रावणहृतां ताभ्यां वचसा चष्टमैथिलीम् आत्मनः सुमहत्कर्म व्रणैरावेद्य संस्थितः। तयोस्तस्मिन्नवीभूत पितृव्यापत्तिशोकयोः पितरीवाग्निसंस्कारात् पराववृतिरे क्रियाः। वधनिर्धृतशापस्य कबन्धस्योपदेशतः मुमूर्छ सख्यं रामस्य समानव्यसने हरौ। स हत्वा वालिनं वीरः तत्पदे चिरकाङ्क्षिते धातोस्थान इवादेशं सुग्रीवं सन्न्यवेशयत्। इतस्ततश्च वैदेही मन्वेष्टुं भर्तृचोदिताः कपयश्चेरुरार्तस्य रामस्येव मनोरथाः प्रवृत्तावुपलब्धायां तस्याः सम्पाति दर्शनात् मारुतिः सागरं तीर्णः संसारम् इव निर्ममः। पूर्वस्मिन् वर्गे अस्माभिः खरदूषणादीनां राक्षसानां सर्वेषां वधः जातः इति कथाभागः दृष्टः। इदानीम् अद्य अग्रे सरामः। रघुवंशस्य द्वादशस्य सर्गस्य 51तमः श्लोकः। राघवास्त्रविदीर्णानां रावणं प्रतिरक्षसां तेषां शूर्पणखैवेका दुष्प्रवृत्तिहराभवत्। सर्वे राक्षसाः मृताः, एका शूर्पणखा एव जीविता अवशिष्टा आसीत्। सा इमां वार्तां रावणं प्रति अनयत् इति अस्य श्लोकस्य अर्थः। बहु सरलः श्लोकः। राघव अस्त्रविदीर्णानां रावणं प्रतिरक्षसां तेषां शूर्पणखा एव एका दुष्प्रवृत्तिहरा अभवत्। अभवत् इति क्रियापदं। का अभवत्? शूर्पणखा एका एव दुष्प्रवृत्तिहरा अभवत्. Now we have crossed 50 shlokas. So now I am going to start taking shortcuts in the Anvaya. Instead of writing separate questions for each word in the shloka, I am going to combine the related words in the shloka to make a small sentence, and we will ask an appropriate question so that the corresponding sentence comes as an answer. This is so that we can go a little faster, and I think it is an unnecessary repetition given that we have come across so long, already covered 50 shlokas. अतः का अभवत्? शूर्पणखा एका एव दुष्प्रवृत्तिहरा अभवत्। दुष्प्रवृत्तिहरा इत्युक्ते अशुभां वार्तां नयति सा। दुष्प्रवृत्ति इत्युक्ते अशुभा वार्ता। अयं प्रादितत्पुरुषः समासः। दुष्टा प्रवृत्तिः। दुष्ट इत्युक्ते अशुभं, प्रवृत्तिः इत्युक्ते वार्ता। अमरकोशे निर्देशः अस्ति वार्ता प्रवृत्तिर्वृत्तान्त उदन्तस्यादथाव्ययः। अतः प्रवृत्ति इत्युक्ते वार्ता, दुष्टा इत्युक्ते अशुभा, अशुभा वार्ता
तां वार्तां हरति इत्युक्ते नयति, कैरीज इट, सा दुष्प्रवृत्तिहरा। एतादृशी शूर्पणखा एका एव इत्युक्ते एकाकिनी, सर्वे राक्षसाः अम्रियन्त, तेषां मृत्योः वार्ता एका एव शूर्पणखा या जीविता अवशिष्टा आसीत् सा रावणं प्रति अनयत् इति आशयः। शूर्पणखा एका एव दुष्प्रवृत्तिहरा अभवत्। केषां दुष्प्रवृत्ति? दुष्प्रवृत्ति इत्युक्ते अशुभा वार्ता। केषाम् अशुभा वार्ता? रक्षसाम् इत्युक्ते राक्षसानाम् अशुभा वार्ता। रक्षसां दुष्प्रवृत्तिहरा इत्युक्ते राक्षसानाम् अशुभस्य वार्तां नयति सा। इदानीम् अत्र द्रष्टुं शक्यते अयम् असमर्थसमासः अस्ति। किमर्थमिति चेत् दुष्प्रवृत्तिहरा इत्युक्ते शूर्पणखा, रक्षसां शूर्पणखा इति नास्ति, रक्षसां दुष्प्रवृत्तिः। So if you take a sentence, rakshasam dushpravrittehe hara, assuming it's a right sentence, in such a case, the word dushpravrittehe will form an anvaya with rakshasam rather than with hara. So you cannot combine dushpravrittehe and hara. The rakshasa word must get combined with dushpravrittehe first, but that's not what is done. Dushpravritti has been combined with hara first. अतः अयम् असमर्थसमासः रक्षसां हरा इति नास्ति, रक्षसाम् इति पदं दुष्प्रवृत्तिः इत्यनेन सह एव अन्वेति, हरा इत्यनेन सह न अन्वेति। नो चेत्, if you don't want to go with this asamartha samasa, there is another option. You can use nirdharana shashti, one amongst many. So pandaveshu arjunaha or pandavanam arjunaha. In the 10th chapter of Bhagavad Gita, there are lots of examples of nirdharana shashti, masanam margashirshoham, and so on. Multiple examples are there. One amongst many, tatra nirdharana shashti prayujyate. अतः राक्षसानाम् इत्युक्ते रक्षसां शूर्पणखा, राघवस्य अस्त्रेण विदीर्णाः इत्युक्ते मृत्युं प्राप्तः इत्येव न, येषां हानिः जाता, तादृशाः सर्वे राक्षसाः, तेषु नो चेत् तेषां, षष्ठी अपि प्रयुज्यते सप्तमी अपि प्रयुज्यते, तेषाम् अन्यतमा शूर्पणखा इति अपि अन्वयः अत्र सम्भवति। राक्षसेषु अन्यतमा या शूर्पणखा सा वार्ताम् अनयत् इति आशयः। कीदृशाः एते राक्षसाः? यथा इदानीमेव मया उक्तं, राघवास्त्रविदीर्णाः, रामस्य अस्त्रैः ये मृत्युं प्राप्ताः, भग्नाः जाताः. So if you want to take the paksha of nirdharana shashti, you cannot say mrityum praptaha because Shurpanakha is going to be included in that. So you say bhagnaha jataha means destroyed or devastated iti ashayah. If you want to take the rakshasam dushpravruttihara, you can say mrityum praptaha. Ataha raghavastra vidirnaha, raghavasтрaihi vidirnaha. Raghavah ityukte Ramaha, astram ityukte ayudham, राघवस्य अस्त्रं राघवास्त्रं, राघवास्त्रैः विदीर्णम् इत्युक्ते छिन्नं, भग्नं, विभाजितं, मृत्युं प्राप्तं। रामस्य अस्त्रैः ये राक्षसाः मृत्युं प्राप्तवन्तः, तेषां वार्तां शूर्पणखा अनयत्। नो चेत् रामस्य अस्त्रैः येषां हानिः जाता, तेषु अन्यतमा शूर्पणखा वार्ताम् अनयत् इति अत्र उभयथा अर्थः संभवति. And then one last part of the shloka is remaining, Ravanam prati. Very simple, we almost assumed it throughout the discussion. Kam prati ityukte towards whom? Ravanam prati. Sa ityukte shurpanakha Ravanam prati vartam anayat iti ashayah. Anvayam pashyamah. Tesham राघवास्त्र विदीर्णानां रक्षसां शूर्पणखा एव एका रावणं प्रति दुष्प्रवृत्तिहरा अभवत्। रामस्य अस्त्रैः मृत्युं प्राप्तवतां राक्षसानाम् अशुभां वार्तां केवलम् एका एव शूर्पणखा रावणं प्रति अनयत् इति अर्थः।
रामबाणैः राक्षससैन्ये निहते सति, सति सप्तमी अस्ति, राक्षससैन्ये निहते सति रावणम् एतां दुर्वार्तां श्रावयितुं शूर्पणखा एव अवशिष्टा अभवत्। सा सर्वं वृत्तान्तं निवेद्य रावणम् उत्तेजितवती. She provoked the Ravana, and now right in next or next two more shlokas the Sita Harana will happen. रघुवंशस्य 12 सर्गस्य 25तमः श्लोकः। निग्रहात् स्वसुराप्तानां वधाच्च धनदानुजः रामेण निहितं मेने पदं दशसु मूर्धसु। शूर्पणखातः एतां वार्तां श्रुत्वा रावणः बहु सन्तप्तः जातः, किञ्चित् भीतः अपि जातः इति वर्णनम् अत्र अस्मिन् श्लोके कृतम् अस्ति। पदच्छेदः निग्रहात् स्वसुः आप्तानाम्. Understand the vigraha. The shloka says swasuraaptanam. There is no swasura and there is no sura. It is swasuhu plus aptanam. Nigrahad swasuhu aptanam vadhat cha dhanadanujaha ramena nihitam mene padam dashasu मूर्धसु. किम क्रियापदम? मेने अमन्यत अचिन्तयत् इति आशयः। मन इति धातुः दिवादिगणे अस्ति, मन्यते इति रूपं भवति, तनादिगणे अस्ति, मनुते इति रूपं भवति। उभयोः धातुवोः लिट् लकारस्य प्रथमपुरुषैकवचनं मेने अचिन्तयत् अमन्यत इति आशयः। कः अमन्यत? धनदानुजः इति कर्तृपदम्। रावणः अमन्यत। धनदस्य अनुजः धनदानुजः। Ravana was the younger brother of Kubera. Kuberasya anujaha. How is Dhanada the name of Kubera? Dhanam dadati iti dhanadaha ityukte Kuberaha. Anujayate iti anujaha, younger brother. So the family tree goes like this. The name of Ravana's father is Vishravaha. Vishravas iti pratipadikam Vishravaha. Vishravasah dve patnyau astam. So two wives, Kaikasi and Devavarnini. From Kaikasi he had 4 offsprings, and from Devavarnini he had only one offspring, Kubera. So they are step brothers. अनेन प्रकारेण धनदस्य अनुजः धनदानुजः इत्युक्ते कुबेरस्य अनुजः रावणः अमन्यत. किम अमन्यत? रामेण दशसु मूर्धसु पदम निहितम. द एंटायर सेकेंड लाइन. रामेण दशसु मूर्धसु पदम निहितम सह मेने. Let's see each word one by one. Dashasu ityukte dash sankhyankeshu, 10 in number. Murdhasu, मूर्धन इत्युक्ते शिरः. मूर्धन इति नकारान्त पुल्लिंग शब्दः, मूर्धा इति प्रथमैकवचनं, मूर्धसु इति सप्तमी बहुवचनं. Ravana had 10 heads, अतः दशसु अपि मूर्धसु सर्वेषु दशसु अपि मस्तकेषु रामेण पदं निहितं, चरणं स्थापितम् अस्ति, नो चेत् तस्य चरणे स्थापिते स्तः इति आशयः. Essentially Rama is now sitting on my head इति रावणः अचिन्तयत्. मम दशसु अपि शिरस्सु रामेण स्वस्य पादः स्थापितः अस्ति. He is overruling me. रामेण मम अवमानः कृतः, मम प्रतिष्ठा नष्टा जाता इति रावणः अचिन्तयत् इति अत्र आशयः. रामेण दशसु मूर्धसु पदं निहितम् इति धनदानुजः मेने. The remaining part, निग्रहात् स्वसुराप्तानां वधाच्च इति
तस्य कारणमस्ति, नो चेत् तस्य समयः, कदा मेने, नो चेत् किमर्थं मेने, उभयथा अन्वयः भवितुमर्हति। निग्रहात् स्वसुः, आप्तानां वधात् च। So two things, स्वसुः निग्रहात्, आप्तानां वधात्। स्वसुः निग्रहः, निग्रहः इत्युक्ते निरोधः, तिरस्कारः, भर्त्सना। स्वस्य स्वसुः भगिन्याः अपमानः जातः, भर्त्सना जाता, स्वसुः निग्रहः अभवत् इति कारणात्। रामलक्ष्मणौ स्वस्य भगिन्याः भर्त्सनां कृतवन्तौ, इत्युक्ते तस्याः नासिकाकर्णं च कृतम् इति कारणात् रावणः एतत् सर्वम् अमन्यत इति एकं कारणम्। अपरं कारणं किम्? आप्तानां वधात्। आप्तः इत्युक्ते स्वकीयः, विश्वस्तः, हितैषी। खरदूषणादयः तस्य आप्ताः आसन्। एतेषां सर्वेषां राक्षसानां हननम् इत्युक्ते घातः, इत्युक्ते वधः जातः। खरदूषणादि राक्षसानां रामेण वधः कृतः इति द्वितीयं कारणम्। आप्तानां वधात्, स्वसुः निग्रहात् तथा च आप्तानां वधात्। स्वस्य भगिन्याः नासिकाकर्णौ च कृतौ इति ज्ञात्वा, तथा च खरादयः राक्षसाः अपि हताः इति ज्ञात्वा, रावणः रामेण दशसु मूर्धसु पदं निहितम् इति मेने इति आशयः। Before we go to the Anvaya, one small grammatical point I want to explain or just mention. Here for Vadha, I have given multiple synonyms. Hananam iti asti, Ghataha iti asti, Maranam iti asti. Many of you might think of yet another synonym called Hatya. However, Hatya is not a valid Sanskrit word. The word Hatya can only be used as an Uttarapada to a samasa. So you can say Brahma Hatya, Rakshasa Hatya, Ashwa Hatya, Go Hatya. All these examples are acceptable, but the word Hatya cannot be used as it is. Such a word just does not exist. So Ramena Rakshasanam Hatya Kruta iti vaktum na shakyate. Ramena Rakshasa Hatya Kruta नो चेत् रामेण राक्षसानां वधः कृतः इति वक्तव्यम्। अन्वयं पश्यामः। स्वसुः निग्रहात्, आप्तानां वधात् च धनदानुजः रामेण दशसु मूर्धसु पदं निहितं मेने। स्वस्य भगिन्याः तिरस्कारः जातः, तथा च स्वस्य आप्तानां वधः अभवत् इति सर्वं श्रुत्वा कुबेरस्य अनुजः रावणः रामेण मम दशसु अपि मस्तकेषु पदं स्थापितम् अस्ति इति अचिन्तयत्। पुस्तके दत्तः अर्थः। शूर्पणखायाः वैरूप्यकरणेन खरदूषणादीनां स्वबन्धूनां वधात् च रावणस्य 10 अपि शिरांसि रामपादनिक्षेपेण इव अवमानभारेण अवनतानि आसन् इति पुस्तके दत्तः आशयः। रघुवंशस्य 12 सर्गस्य 53तमः श्लोकः। रक्षसां मृगरूपेण वञ्चयित्वा स राघवौ जहार सीतां पक्षीन्द्र प्रयास क्षणविघ्नितः। Now look at this. Kalidasa, who spends verses after verses in explaining just how the mental state of Rama was, or in the stories like that of the Jayanta or Virodha and so on. So small things, even the battle of Khara and Dushana, some 6 to 7 shlokas have been spent. The same Kalidasa captures 3 most important stories of Ramayana in a single shloka. So anytime you give the story of Ramayana, these are the 3 things that you always give. The Maricha Rakshasa taking the form of a deer
trying to deceive Rama and Lakshmana. Then the Lakshmana Resha, then Lakshmana goes, Ravana comes in form of a sadhu, tries to abduct her. Then on the way back, Jatayu bird tries to fight with Ravana, and then Ravana kills Jatayu and moves on. All this really crux of Ramayana has been completely captured in one sloka in a very concise manner. रक्षसां मृगरूपेण वञ्चयित्वा स राघवौ जहार सीतां पक्षीन्द्र प्रयास क्षणविघ्नितः. पदच्छेदं पश्यामः. रक्षसा मृगरूपेण वञ्चयित्वा स राघवौ जहार सीतां पक्षीन्द्र प्रयास क्षणविघ्नितः. किं क्रियापदं? जहार. यथा मया उक्तम्, इदानीं we will start writing larger sentences. सः सीतां जहार. सः इत्युक्ते धनदानुजः इत्युक्ते रावणः सीतायाः हरणं कृतवान्. लिट् लकारस्य प्रथमपुरुषैकवचनस्य रू धातोः रूपमस्ति जहार. कथं जहार? राघवौ रक्षसां मृगरूपेण वञ्चयित्वा. Everything is in the first line. राघवौ इत्युक्ते रामलक्ष्मणौ वञ्चयित्वा dishonestly, by cheating, वञ्चनां कृत्वा प्रतारणां कृत्वा प्रलम्भनं कृत्वा. वञ्च इति चुरादिगणस्य धातुः अस्ति, तत्र प्रेरणार्थे णिजन्तः. सो चुरादिगणस्य धातुः अस्ति, अतः स्वार्थे णिच् प्रत्ययः तु अवश्यं भवति, परन्तु प्रेरणार्थे णिच् प्रत्ययः अपि भवति. प्रेरणार्थे किमर्थं? रावण डिड नॉट चीट हिमसेल्फ. रावणः स्वयं वञ्चनां न कृतवान्. He might have cheated Sita by saying that I am a sadhu and so on, but he did not directly cheat Rama and Lakshmana. मारिच राक्षसं सः वञ्चयितुं प्रेरितवान्. अतः वञ्चन क्रियायाः कर्ता मारीचः, वञ्चन क्रियायाः कारिता रावणः. अतः वञ्चयित्वा इति निजन्तस्य त्वा प्रत्ययन्तं रूपम् अस्ति, and therefore he uses the word rakshasa in tritiya. निजन्त प्रयोगे शुद्ध कर्तृपदस्य तृतीया भवति. पुत्रः पत्रं लिखति and पिता पुत्रेण पत्रं लेखयति. Anytime there is a nijanta sentence, the karta of the main kriya goes in tritiya. So मारीचः वञ्चनां करोति, रावणः मारीचेन वञ्चनां कारयति. That's why tritiya has been used. रक्षसा इत्युक्ते मारीच राक्षसद्वारा. मृगरूपेण is करणे तृतीया. So you have कर्तरि तृतीया and you have करणे तृतीया. karanam kimartham? Mruga is a sadhana, is a technique by which the vanchana was done. So mrugasya harinasya rupena, mrugasya rupam dhrutva marichaha rama lakshmanayoho vanchanam krutavan tam tadrishim vanchanam kartum ravanaha प्रेरितवान्. अतः रावणः रक्षसां मृगरूपेण राघवौ अवञ्चयत्, तथा कृत्वा सः सीताम् अहरत् इति आशयः. So we have seen most of the words. सः इत्युक्ते रावणः राघवौ रक्षसां मृगरूपेण वञ्चयित्वा सीतां जहार. The only one big samasthapada is remaining. कीदृशः रावणः? पक्षीन्द्र प्रयास क्षण विघ्नितः. Let's see each word one by one. Pakshindraha, Pakshinam Indraha, Khaganam Swami. Now technically he might not be the leader of the Khagas, but that's how it's being described. Jatayuhu. Jatayu is not an ukaranta word. Jatayush iti pratipadikam asti. You can take it sakaranta or shakaranta. So technically there is a sa, but because of the Tripadi Sutra it becomes a sha. So Jatayush iti pratipadikam. जटायुः इति प्रथमैकवचनम्. अयं पक्षीन्द्रः. प्रयासः इत्युक्ते यत्नः, परिश्रमः, युद्धरूपी पराक्रमः. पक्षीन्द्रस्य प्रयासः पक्षीन्द्रप्रयासः. अतः सः पक्षीन्द्रः रावणेन सह युद्धं कृतवान् इति आशयः. कियान् समयः? क्षणम्.
अल्पसमयं यावत् 4 to 5 minutes अल्पसमयं यावत् तस्य युद्धेन रावणस्य हरणकार्ये विघ्नं जातम्. विघ्नित looks like a krudanta kta pratyanta. It is not a kta pratyanta. There is no dhatu over here. Vignaha asya sanjataha. The one whose vighna has arrived. अस्मिन् अर्थे इतच् इति तद्धित प्रत्ययः अत्र अस्ति. विघ्नः इत्युक्ते प्रत्यूहः, ऑब्स्टैकल, अंतरायः. यस्य विघ्नम् आगतं सः विघ्नितः. रावणस्य हरणकार्ये विघ्नम् आगतम्, अतः रावणः विघ्नितः अभवत्. कियन्तं कालं यावत्? क्षणं यावत्. अतः क्षणं यावत् विघ्नितः. किञ्चित् कालं यावत् तस्य प्रयासे विघ्नम् आगतम्, अतः रावणः क्षणविघ्नितः अभवत्. केन कारणेन सः क्षणविघ्नितः जातः? पक्षीन्द्र प्रयासेन. सो दैट इज तृतीया तत्पुरुष. पक्षीन्द्र प्रयासेन क्षणविघ्नितः इति पक्षीन्द्र प्रयास क्षणविघ्नितः. जटायुषः पराक्रमेण यस्य हरणकार्ये किञ्चित् समयं यावत् विघ्नमागतं तादृशः रावणः. सीतायाः हरणसमये जटायुः रावणस्य अवरोधं कृतवान्, तेन सह युद्धं कृतवान्. अतः रावणस्य, टाइपिंग मिस्टेक, रावणस्य हरणकार्ये किञ्चित् समयं यावत् विघ्नम् आगतम् इति आशयः. अनेन प्रकारेण तिस्रः कथाः कालिदासेन एकस्मिन् एव श्लोके निबद्धाः वर्तन्ते. रक्षसा मृगरूपेण राघवौ वञ्चयित्वा सः पक्षीन्द्र प्रयास क्षण विघ्नितः सन् सीतां जहार. मारीच राक्षसं मृगरूपेण सम्प्रेष्य रामलक्ष्मणयोः वञ्चनां कृत्वा रावणः सीतायाः हरणम् अकरोत्. मार्गे जटायुः तेन सह अयुध्यत, येन तस्य इत्युक्ते रावणस्य कार्ये किञ्चित् समयं यावत् विघ्नम् उदभवत्. मृगरूपधारिणा मायाविना मारीचेन रामलक्ष्मणौ वञ्चयित्वा अपवाह्य जटायुषा प्रतिरुद्धः अपि रावणः सीताम् अपाहरत्. जटायुर्नामा गृध्रराजः दशरथस्य सखा आसीत्. So that story is actually going to come in the next shloka. सीता दशरथस्य स्नुषा इति तां रावणात् रक्षितुं सः पक्षी राक्षसं निरुद्धवान् हतः इति आशयः. महोदय, तत्र मृगरूपेण इति करणे तृतीया इति उक्तवान् खलु, तद् साक्षात् मृगरूपः मारीचः भवितुं न अर्हति वा? तदपि भवितुमर्हति. मृगं रूपं यस्य सः मृगरूपः मारीचः तादृशमपि भवितुमर्हति. The way I broke it up is रक्षसा मृगरूपेण इत्युक्ते मृगस्य रूपेण, मृगस्य रूपस्य साहाय्यं स्वीकृत्य. But that's also possible. मृगस्य रूपं, मृगम् इति रूपं यस्य सः मृगरूपः, मृगरूपेण रक्षसा. That's also possible. अत्र ऋधातोः अपहरणम् इति अर्थः अस्ति खलु? अपहरणम् इति अर्थः अस्ति. पूर्वसूत्रे तु नयति इति अर्थः. ऋधातोः बहवः अर्थाः सन्ति. मेन अर्थ इज टू कैरी. दिस इज सेकेंडरी. सो अपहरणम् इति द्वितीयः अर्थः. मुख्यः अर्थः तु नयति इति अस्ति. रघुवंशस्य 12 सर्गस्य 54तमः श्लोकः. तौ सीतान्वेषणौ गृध्रं लूनपक्षमपश्यताम् प्राणैर्दशरथ प्रीतेरनृणं कंठवर्तिभिः. इदानीं रामः लक्ष्मणः च सीताम् अन्विषन्तौ गच्छन्तौ स्तः. तौ गृध्रं जटायुषम् अपश्यताम् इति आशयः. तौ सीतान्वेषणौ गृध्रं लूनपक्षम् अपश्यताम् प्राणैः दशरथ प्रीतेः अनृणं कंठवर्तिभिः. First line is very simple to understand.
there is a little bit of discussion in the second line. किं क्रियापदम् अपश्यताम्, तौ अपश्यताम्, तौ इत्युक्ते रामलक्ष्मणौ कीदृशौ सीतान्वेषिणौ, सीताम् अन्विषति इति शीलम् अस्य, सः सीतान्वेषी सीतान्वेषिन् इति प्रातिपदिकं, द्वौ अपि इत्युक्ते रामलक्ष्मणौ सीतान्वेषिणौ आस्ताम्, सीतायाः अन्वेषणार्थं भ्रमणं कुर्वन्तौ आस्ताम्, तौ अपश्यताम्, तौ दृष्टवन्तौ, किं दृष्टवन्तौ, लूनपक्षं गृध्रम्, लून इत्युक्ते छिन्न कट ऑफ, पक्ष इत्युक्ते विंग्स फेदर्स छदः पत्रम्, जटायुषः इत्युक्ते गृध्रस्य पक्षौ रावणेन कृतौ छिन्नौ आस्ताम्, तादृशः जटायुः इत्युक्ते लूनौ पक्षौ यस्य सः तादृशः लूनपक्षः जटायुः रामेण लक्ष्मणेन च दृष्टः इति प्रथमायाः पंक्तेः आशयः। लूनपक्षं गृध्रं तौ सीतान्वेषिणौ अपश्यताम्। इतोपि कीदृशं गृध्रं, one more विशेषण is there in the next line, प्राणैः दशरथ प्रीतेः अनृणम् इति उच्यते, अनृणं ऋणरहितं गृध्रं तौ अपश्यताम्, यस्य किमपि ऋणं नासीत्, न ऋणं यस्य, बहुव्रीहि समासः अस्ति, न ऋणं यस्य इति अनृणः, अनृणः जटायुः गृध्रः, तस्य किमपि ऋणं नासीत्, तादृशं जटायुषं तौ अपश्यताम् इति आशयः। Now ऋणं नासीत् means what? What's the context? So दशरथ प्रीतेः अनृणम्, जटायुषः दशरथ प्रीतेः विषये ऋणं नासीत्। दशरथ प्रीतिः इत्युक्ते दशरथस्य प्रीतिः, सो दशरथस्य प्रीतेः विषये जटायुषः ऋणं नासीत्। कः अर्थः? So the story goes that Jatayu was a close friend of Dasharatha, and therefore he considered it's his responsibility to protect the daughter-in-law of Dasharatha when she was being abducted. Jatayuhu Dasharathasya mitram asit, Dasharathasya tasmin pritihi asit, tasyaha pritehe karanadeva Jatayuhu Dasharathasya snusham इत्युक्ते सीतां रक्षितुं रावणेन सह युद्धं कृतवान्। अनेन प्रकारेण स्वस्य मित्रस्य मित्रधर्मः, मित्रधर्मस्य अपि ऋणम् अस्ति इति मत्वा तादृशात् ऋणात् सः मुक्तः जातः। I don't know the story, but maybe at some point in the past Dasharatha might have helped something to Jatayu. There was a runa of that friendship. तस्मात् ऋणात् इदानीं दशरथस्य सुनुषायाः रक्षणं तादृशः प्रयासः कृतः, तस्मिन् प्रयासे सः प्राणान् अपि मुमोच, अतः इदानीं सः ऋणमुक्तः जातः इति आशयः। Now there is some important Vyakarana aspect over here. If you look at the way sentence is constructed, Dasharatha Pritehe Anrunam, Anruna is Grudhra because it links with Grudhram. Anrunam Lunapaksham Grudhram. Ataha Anrunaha iti Grudhraha. Dasharatha Priti, on the other hand, links not to the Grudhra but to the Runa. So Dasharatha Pritehe Runam Nasti Yasya iti Artha Ishyate. So there are two pairs. There is a pair called Dasharatha Pritehe Runam and there is a pair called Runam Nasti. The full sentence is Dasharatha Pritehe Runam Nasti. In this sentence, the tighter bond is Dasharatha Pritehe Runam. So Runa iti shabdaha adau Dasharatha Pritihi ityanena saha niveti, Dasharatha Pritehe Runam iti samasam krutva Dasharatha Pritriuna
इति शब्दः अनन्तरं नास्ति इत्यनेन सह अन्वेति। ऋण इति शब्दः प्रारम्भे यदि नास्ति इत्यनेन बहुव्रीहि समासे यदि भागं गृह्णाति तर्हि तदनन्तरं दशरथ प्रीतेः गृध्रः इति अन्वयः न सम्भवति। सो दिस इज अगेन असमर्थ समास। दशरथ प्रीतेः गृध्रः इति अन्वयः नैव सम्भवति, तथापि अत्र समासः कृतः दृश्यते इति आशयः। One last component is remaining. प्राणैः कंठवर्तिभिः कथम सः ऋणमुक्तः जातः? So there are two ways. He can actually protect Sita, kill Ravana or let him go away alone and protect Sita. So that's one way. But he was not doing that. He could not do that. Instead, he ended up with even more severe way by giving his own life. कंठवर्तिभिः प्राणैः दशरथस्य स्नुषायाः रक्षणकार्ये सः स्वस्य प्राणानां त्यागं कृत्वा ऋणमुक्तः जातः इति आशयः। कंठवर्तिन्, कंठे वर्तते इति शीलम् अस्य। The prana is now come up and is lying in the kantha, which means it's about to escape any moment. कंठे विद्यमानः बहिः आगन्तुं यतमानः तादृशः प्राणः शरीरवायुः पंचप्राणाः रावणस्य प्रहारैः जटायुः मृत्युसमीपे गतः आसीत्। तस्य प्राणाः उत्क्रम्य कंठप्रदेशे स्थिताः आसन्। So this means two things. One is now they are about to come out, and second is the kantha pradesha is primarily used for talking. So the only energy that he was saving was for telling Rama and Lakshmana that Sita has been abducted by Ravana. So kanthe pranaha tadartham eva asan anantaram achiradevate bahihi gamisyanti iti arthaha मित्रप्रीत्यर्थं स्वस्य प्राणानां जटायुषा दानं दत्तम् अतः सः ऋणमुक्तः जातः इति अत्र आशयः। अन्वयं पश्यामः। तौ सीतान्वेषिणौ कंठवर्तिभिः प्राणैः दशरथ प्रीतेः अनृणं लूनपक्षं गृध्रम् अपश्यताम्। दशरथ प्रीत्या तस्य स्नुषायाः रक्षणं कुर्वतः यस्य पक्षौ छिन्नौ तथा प्राणाः कण्ठागताः आसन् अतश्च यः दशरथस्य ऋणात् मुक्तः जातः आसीत्। Understand, because of the love of Dasharatha, he was protecting his snusha. While doing that, rakshanam kurvatah tasya pakshau छिन्नौ प्राणाः कण्ठागताः अतः ऋणात् मुक्तः तादृशं जटायुषं सीतायाः अन्वेषणार्थं भ्रमन्तौ रामलक्ष्मणौ अपश्यताम् इति अर्थः। पुस्तके दत्तः अर्थः एतादृशः। रामलक्ष्मणौ सीताम् अन्विषन्तौ रावणेन छिन्नपक्षतया कण्ठागतप्राणं दशरथसख्यात् ऋणविमुक्तं जटायुषं दृष्टवन्तौ इति आशयः। Mahoday, shouldn't it be Dasharate Preetihi, like Dasharathasya Preetihi is also the same? Yeah. Dasharathasya Preetihi, Dasharathe Preetihi, both of them are possible. Dasharathe Preetihi, you have to do circus while doing that samasa. So I did Dasharathasya Preetihi. Dasharathe Preetihi is exactly the meaning that we want to explain, but still you say Dasharathasya Preetihi.